नानाविधाभिधानाय नानागमविधायिने कैवल्यकल्पतरवे कल्याणगुरवे नमः यस्य प्रसादादहमेव सर्वं मय्येव सर्वं परिकल्पितं विदानामि सदात्मरूपम् श्रीमद्वराजनगुरुं प्रणतोऽस्मि सद्गुरु चरणारविन्दाभ्यां नमः हृद्यास्मभ्ये नमसो भदद्याम् अनुराधान् हविषा वर्धयन्तः दीर्घायुष्यमस्तु आगमार्थं तु देवानां गमनार्थं तु रक्षताम् अश्रेण घण्टां कृसन्ताड्य आचार्यः आक्षतान् गृहीत्वा मुष्टिमुद्रां प्रकल्प्य शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजम् ॐ भूः प्राणानायम्य अमृतं ब्रह्मा श्रीपरमेश्वराज्ञया पार्वती परमेश्वर प्रीत्यर्थं ताराबलं चन्द्रबलं तदेव गौरीपदे देवं स्मरामि परिसमाप्त्यर्थम् आदौ महागणपति पूजां करिष्ये आदौ महागणपति आराधनं करिष्ये अयं मे हस्तो भगवान् अयं मे भगवत्तरः विश्वभेषजोजगं शिवाभिमर्षणः सामान्यार्घ्यं साधयित्वा पात्रे आत्मदत्वा विद्यादत्व शिवदत्वाभ्यां नमः ब्रह्म विष्णु रुद्रेभ्यो नमः गंध पुष्प अक्षदानि निक्षिप्य अस्रेण संरक्ष्य कवचेनावगुण्ठ्य मूलेन धेनुमुद्रां दर्शयित्वा तज्जलेन स्वात्मानं पूजाद्रव्याणि हरिद्राबिम्बं अस्रेण संप्रोक्ष्य याश्च देहस्तैषवः परादा भगवो बभा गणपति बिंबं संस्थाप्य बिंबमूले ओम ज्ञानाय नमः ओम ऐश्वर्याय नमः पद्ममध्ये ओम गणपति मूर्तये नमः श्यामनिभं गणेशं पुरुषारमक्षस्रजमूर्धकाभ्यां वामेधराभ्यां च दधानमीडे नमः विद्यादेहाय नमः ग्लौनेत्रेभ्यो नमः गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोदिभिस्सीदसादनं ॐ ग्लां ग्लौं गं गणपतये नमः इति मूलेनावाह्य सन्निधान सन्निरोधन कालत्रियधेनो पासाङ्कुशमुद्राः प्रदर्श्य स्नानाद्युपचारान् विधाय स्नानानन्तरम् आचमनीयं समर्प्य वस्त्रयज्ञोपवेदाभरणार्थीमानि अक्षतान् समर्प्य पुष्पमालिकां समर्प्य दिव्यपरिमलगन्धान् समर्प्य गन्धानामुपरि हरिद्रा कुङ्कुमचूर्णं समर्प्य ओम गां सुमुखाय नमः एकदन्ताय नमः ओम गां कपिलाय नमः गजगाय नमः ओम गां वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम गां हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः सिद्धि महागणपति स्वामिने नमो नमः नानाविध परिमलपत्र पुष्पाणि सुसर्पगदावरणं गजनील गजेन्द्र गणाधिपतिं प्रणतोऽस्मि विनायक हस्तिमुखं महागणपतये नमः अनेककोटि प्रार्थना पुष्पाञ्जलिं समर्पयामि पुनरक्षतान् गृहीत्वा मुखमुद्रां प्रकल्प्य शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं மாப்பிள்ள போவாங்க
दक्षिणे पार्श्वे दंडकारण्ये अस्मिन् शताब्दे वर्तमाने व्यवहारिके प्रभवादि षट्याः संवत्सराणां मध्ये इदानीं श्रीमदे मंगलकर गुरुमुखी नाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ सम्मासे शुक्लपक्षे मंगलकर प्रथमायां शुभऋतौ वासरस्तु शुक्रवासर संयुक्तायां अस्यां श्रवण नक्षत्र संयुक्तायां अस्यां शुभ नक्षत्र शुभयोग शुभकरण शुभमुहूर्त शुभलग्न एवं गुण सकल सद्गुण विशेषण विशिष्टायां अस्यां वर्तमानायां मंगलकर प्रथमायां शुभदिनो अस्य देवदेवस्य महादेवस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य एकदन्तस्य शूर्पकर्णस्य अभिखण्डाळिवेरप्रियस्य षड्मूषिकारूढस्य विघ्नाद्विच्छेदकस्य कर्पकमहागणपतेः परिपूर्ण कृपाकटाक्षेण च बालगणपति तरुणगणपति भक्तिगणपति वीरगणपति शक्तिगणपति ध्वजगणपति पिङ्गलगणपति उच्छिष्टगणपति विघ्नराज गणपति क्षिप्र गणपति हेरंब गणपति लक्ष्मी गणपति महागणपति भुवनेश गणपति नृत्य गणपति ऊर्ध्व गणपति इत्यादि षोडश महागणपति स्वरूपाणां आलास्य क्षेत्रे आविर्भूतस्य श्रीमदे सोमसुन्दरेश्वर स्वामिनः दक्षभागे दक्षिणाभिमुखस्थिताः श्रीमदे पूर्णि महागणपतेः अनुग्रह वरप्रसाद सिद्ध्यर्थम् आर्तिहरस्य कार्तिकेयस्य परब्रह्मण्यभूत सुब्रह्मण्यस्य श्रीमदे वल्ली देवसेना समेत शरवणभव शिवषण्मुख सुब्रह्मण्य स्वामिनः परिपूर्ण कृपाकटाक्षसिद्ध्यर्थम् देवदेव्याः महादेव्याः अखिलाण्डकोटि ब्रह्माण्डनायिकायाः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिस्वरूपिण्याः पराभट्टार्यम्बिकायाः श्रीमदे मीनाक्षी अम्बिकायाः परिपूर्ण कृपाकटाक्षसिद्ध्यर्थं वामा ज्येष्ठा काली कलविकरणी बलविकरणी बलप्रमथनी सर्वभूतदमनी इत्यादि अष्टशक्तिस्वरूपिण्याः श्रीमदे सल्लत्कम्पण्डिनाम्नालङ्कृत शीतला अम्बिकायाः परिपूर्ण कृपाकटाक्षसिद्ध्यर्थं मंत्रवदवर्णभुवनदत्वकलात्मक षडध्वमूर्तिदृश्यमान बिन्दुमध्यवर्तित कृशानुमण्डल सुन्दर मन्दिराभ्यन्तर माणिक्यवर्ण दीपाकार स्वरूपस्य श्रीमदे सोमसुन्दरेश्वर करुणामूर्तेः परिपूर्ण कृपाकटाक्षसिद्ध्यर्थम् अस्मिन् दिने प्रातःकाल समये करिष्यमाण श्रीमदे सल्लत्कम्मण् नाणकस्य जीर्णोद्धारण अष्टबन्धन महाकुम्भाभिषेकाख्य महाशान्तिकर महामङ्गलकर्मणि प्रातःकाल समये अस्मिन् दिने करिष्यमाण श्रीमदे महागणपति महालक्ष्मी आदित्यादि नवग्रह धनपूजा गोपूजा गजपूजाख्य महाशान्तिकर महामङ्गलकर्मणि आचार्ययोगेन अन्योन्य सहायेन वयं मध्य करिष्यामः इति संकल्प्य तदर्थं स्थलशुद्ध्यर्थं समस्त द्रव्य उपकरण शुद्ध्यर्थं आत्मशुद्ध्यर्थं शरीरशुद्ध्यर्थं शुद्ध्यर्थस्वस्ति पुण्याहवाचन वरुणाराधन पूजां करिष्ये इति संकल्प्य अक्षतान् उत्तरतः निरस्य गजाननपद्मार्कं गजाननमहर्निशं महागणपतये नमः कराङ्कार्घ्यं दत्त्वा आचार्यस्य स्वकृति संयोज्य अर्घ्यां पुनः ब्रह्मकुम्भम् अस्रेण सम्प्रोक्ष्य ॐ अनन्ताय नमः ॐ ज्ञानाय नमः ॐ ऐश्वर्याय नमः तन्मध्ये ॐ करुणमूर्तये नमः शान्तिधवलं धागे वरुणं मकराजनम् तत्त्वायामि ब्रह्मणा वन्दमानः सदा शान्ते यजमानो हविर्भिः
तत्त्वैनं पूज्य ॐ वं वरुणाय नमः ॐ वं स्वरूपिणे नमः ॐ महापदये नमः ॐ दीर्घराजाय नमः ॐ पश्चिमाधिपतये नमः पर्जन्याधिपतये वरुणाय नमः नानाविधपरिमलपत्रपुष्पाणि धूपमाग्रापयामि ॐ घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः पर्जन्यो वा अभावायतनम् यं पर्जन्यस्यायतनं वेद आवो वै पर्जन्यस्यायतनम् यदेवं वेद आयतनवान् भवति पर्जन्याधिपतिये वरुणाय नमो नमः इदं वेदोक्तमन्त्रपुष्पाञ्जलिः मूलमन्त्रं यथा शीघ्रं विद्वान् तद्दशाभ्युतो गायत्रीं तु दत्त्वा मुख्यादिगुरुशिवोद्दानं गृहाणा स्मकृतं जपं सिद्धिर्भवति मे देवा तत्प्रसादाज्जलाधिपा जपं समर्प्य प्रार्थ्य नमो नमस्ते स्फटिकप्रभाय सुषेणहाराय सुमङ्गलाय सुपाशहस्ताय धशासनाय जलाधिनाथाय नमो नमस्ते पर्जन्याधिपतये वरुणाय नमो नमः अनेक कोटि प्रार्थना पुष्पांजलि आचार्यः अक्षतांजलिर्य अस्मिन् पुण्याः वाचन जप कर्मणि सर्वेभ्यो शिवद्विजेभ्यो नमः वयं कुर्मः ओम वाक्यदा स्वागसंतो संतापान्तो सोमनस्य मस्तो अक्षतं चारिष्टं चास्तो सोमवाहार्योस्तो स्वस्ति दक्षिणा पांतो अस्तु विदारे बहरमनोर्य गणेर बृहस्पतिरुचा मनानिद वंशज विश्वेदेवा सोमगाद पृथ्वीमा धर्मामाहितुं सीर मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदीं देवेभ्यः मध्यादं श्रोषेण्यान् मनुष्येभ्यस्तम्मा देवा वन्तु शोभादि वितरोण मद ओम मनस्समाधि यदां प्रसीदन्तु भवन्तः वृद्धिः अविघ्नम् आयुष्यम् आरोग्यम् धनधान्य समृद्धिः वो ब्राह्मणेभ्यः शुभम् ऐशान्यां बहिर्देशे अरिष्टनिरसनम् आज्ञेयामित्पापं तत्प्रतिहतम् सर्वा सम्पदः सर्वशोभनं शुभं कर्म न्याः कालो वाच्यताम् नक्षत्रन्नैति यत्र पश्येत् पुण्याः एव कुरुते ॐ पुण्याहं स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नो बृहस्पतिर्दधातु स्वस्तिं भवन्तो ब्रुवन्तो वृद्ध्यास्महव्यैर्नमसो वसद्य अनुराधान् हविषा वर्धयन्तः यद्धिं भवन्तो ब्रुवन्तो यद्धिः समृद्धिः पुण्यां समृद्धिः शुभं कर्म श्रीमहादेवः प्रियतां भगवान् श्री मीनाक्षी अंबिका समेत सोमसुन्दरेश्वरालयः लथिक्रात्नो अगार्षं विष्णोरश्वस्य वाजिनः आमोहिष्ठामयो भुवस्तानमूर्जे दधातन यो वैश्वतमोरसस्तस्य भादयते हनः तस्मारङ्गमामवो यस्य क्षया यदीवथा हिरण्यवर्णाश्रुतयः पावकाया सुजातः कश्यपो यास्मिन्द्रः या सागुं राजा वरुणो याति मध्ये सत्यान् ददे अवपश्यन् जनानाम्
यासान् देवानि विगृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा वितन्ति शिवेन मा चक्षुषा पश्यताम शिवया ननुवोपस्पृशतद्वनं मे पवमानः सुवर्जनः यः पोता सपुनाडुवा पुनत्वमनबोधिका आदवेदः पवित्रवदे शुक्रेण देववीर्यते यज्ञे पवित्रमर्तिषि ब्रह्मदेन पुनीमहे पवित्रेण सवेन च ईश्वरेवी पुनदी देव्यागादे कामदन्तस्य धमाद्येषु वैश्वानरो रश्मिभिर्मा पुनादो या वा पृथिवी वयसापयोभिः बृहद्भिः सवितस्रुभिः अग्ने दक्षैः पुनाहिमा येनापो दिव्यं दशः इदं ब्रह्म पुनीमहे यत्पावमाने रथ्येति ऋषभः सम्भदगुं रथम् सर्वगुं सपूतमश्नादि सुदितं मातरिश्वना पावमानीर्यो अध्येति ऋषभः सम्भदगुं रथम् तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मथोदकं पावमानी स्वस्ययनीः सुदुघानि पयस्वतीः ऋषभः सम्भदो रसः ब्राह्मणे सुमृदगं पावमानीर्दिशन्तु नः कामान् समर्थयन्तु नः पावमानी स्वस्ययनीः ऋषभः सम्भदो रसः तेन देवा पवित्रेण तेन सहस्रधारेण आजावत्यं पवित्रम् तेन ब्रह्मविदो वयम् इन्द्रस्सुनीति सह मा पुनातु तनो राजा प्रवृणाभः पुनातु मा भूर्भुवः सुवः आदु यज्ञाय दैवी स्वस्तिरस्तु नः भेषजम् सञ्जदुष्पदे करुणाय नमः सकल आराधनैः सुवर्चितम् अहेडमानो वरुणेह बोद्धुर्षगं समान आयु प्रमोषीः अस्मात् कुम्भात् सकल तीर्थाधिपतिं वरुणम् आवागतं यथास्थानं प्रतिष्ठापयामि वास्तोष्पदे विश्वरूपाण्या विषण्य शिवं शुभगं शुभम् अपवित्र पवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् साम्बवीशानं सबाह्याभ्यन्तरश्रुतिः वरुणकुम्भजनेन सर्वत्रं सम्प्रोक्ष्य आचार्यः वेदिका समीपं गत्वा विशेषार्घ्यं परिकल्प्य आपः क्षीरकुशाग्राणि कण्डुला सुमनास्थिताः तस्मिन् आसनमूर्ति ब्रह्मपञ्चक विद्यालेखनेत्रमूलाङ्गैः पुनर्मूलेन सम्पूज्य तज्जलेन वेदिकायाम् अस्रेण सम्प्रोक्ष्य ॐ ह्रीं आधारशक्तये नमः अथ कूर्मशिलासीनां क्षीरोदधितविग्रहाः पाशां विषधरां शक्तिं क्रियाम् आधाररूपिणीं कुन्देन्दुवर्णां वरदां त्रिनेत्रां कोटीरभारां